कार्य करना। ओम हरि ओम। पूर्वोच्चारित ग्रह गुण विशेषण विशिष्टायाम शुभ पूर्ण तथा श्रुति स्मृति पुराणोक्त वेदोक्त फल प्राप्ति कामः पूर्व संकल्पित सर्व जजमानस्य नामहं फ्रांसिस विक्टोरिया कश्यप गोत्र चंदनं समर्पयामि। सुतपित्त घोष अलिमन गोत्र चंदनं समर्पयामि। आशु आकाश पाराशर गोत्र चंदनं समर्पयामि। अर्नाबी बेज सांडिल गोत्र चंदनं समर्पयामि। भार्गव शाह अंबाजी गर गोत्र चंदनं समर्पयामि। श्रेयांश शिवम गर गोत्र चंदनं समर्पयामि। रिद्धिमान राय भरद्वाज गोत्र चंदनं समर्पयामि। दीप ज्योति चंदा कश्यप गोत्र चंदनं समर्पयामि। प्राणिप सिंहा भारदास गोत्र चंद्रम समर्पयामि। नाचिकेत मसूरकर वशिष्ठ गोत्र चंद्रम समर्पयामि। अरुण सभादिंडे कश्यप गोत्र चंद्रम समर्पयामि। विकास चंदेल चनेजा गोत्र चंद्रम समर्पयामि। सौनक सेनगुप्ता शक्ति गोत्र चंद्रम समर्पयामि। राजेश्वरी कश्यप गोत्र चंद्रम समर्पयामि। नागराज एष विष्णु गोत्र चंद्रम समर्पयामि। सबरजी दत्ताराय पाराशर गोत्र चंद्रम समर्पयामि। अरिता सामंता गौतम ऋषि गोत्र चंद्रम समर्पयामि। मनीष मनीष अमुक गोत्र चंद्रम समर्पयामि। आशय भटनागर भरद्वाज गोत्र चंद्रम समर्पयामि। आरती अमुक गोत्र चंद्रम समर्पयामि। अमोघ पल्लीचा कश्यप गोत्र चंद्रम समर्पयामि। प्रभाकर भीमवार अमुक गोत्र चंद्रम समर्पयामि। असीत सिंह वशिष्ठ गोत्र चंद्रम समर्पयामि। जगदीश अयन्ना कश्यप गोत्र चंद्रम समर्पयामि। दिलीप कुमार द्विवेदी गोभिल गोत्र चंद्रम समर्पयामि। ईश्वर सिंह अमुक गोत्र चंद्रम समर्पयामि। श्रीकांत चेन्ना केशा उला श्रीवास्तव गोत्र चंद्रम समर्पयामि। ईश्वर सिंह अमुक गोत्र चंद्रम समर्पयामि। सुदीप्त घोष अलिमल गोत्र चंद्रम समर्पयामि। कार्तिक चटर्जी कश्यप गोत्र चंद्रम समर्पयामि। एम हरिता पिजर्ला गोत्र चंद्रम समर्पयामि। अभिषेक शर्मा राजौरिया गोत्र चंद्रम समर्पयामि। मृगांता टेरोन कश्यप गोत्र चंद्रम समर्पयामि। अमित शर्मा लोमश गोत्र चंद्रम समर्पयामि। लखमा राम पिपलोदा गोत्र चंद्रम समर्पयामि। अंजन ज्योति बोरा कश्यप गोत्र चंद्रम समर्पयामि। श्वेतली उज्ज्वला खपकर कश्यप गोत्र धनिष्ठान चंद्रम समर्पयामि। मुकुल सक्सेना कश्यप गोत्र चंद्रम समर्पयामि। मोरणी कृष्णा सोमंधिया गोत्र चंद्रम समर्पयामि। संदीप चिब काशव गोत्र चंद्रम समर्पयामि। कोता मृजु भानु शेषगिरी राव कश्यप गोत्र चंद्रम समर्पयामि। शिवांगी दुबे उपमन्यु गोत्र चंद्रम समर्पयामि। गोकुलेश कुमार शानिल गोत्र चंद्रम समर्पयामि। अंकित पुरुषोत्तम पटेल कश्यप गोत्र चंद्रम समर्पयामि। संदीप वामन जोशी अमुक गोत्र चंद्रम समर्पयामि। प्रभात कुमार महतो भरद्वाज गोत्र चंद्रम समर्पयामि। सुशांत पाणिग्रही पराशर गोत्र चंद्रम समर्पयामि। ब्रजेश सुरेश भाई खत्री गोठलवाल गोत्र चंद्रम समर्पयामि। शुभम जन अंगरस गोत्र चंद्रम समर्पयामि। वेंकटेश डी अमुक गोत्र चंद्रम समर्पयामि। अमित अभिषेक रावत भरद्वाज गोत्र चंद्रम समर्पयामि। आनंद जय सिंह राव सिंधे सांडिल कौंडिल गोत्र चंद्रम समर्पयामि। प्रभात कुमार महतो भरद्वाज गोत्र चंद्रम समर्पयामि। अनिल गुरुचरण थापर कश्यप गोत्र चंद्रम समर्पयामि। श्री पोता दास कश्यप गोत्र चंदनम समर्पयामि। सप्य नारायणा के अमुक गोत्र चंद्रम समर्पयामि। सोनल जोशी सानिल गोत्र चंद्रम समर्पयामि। माधव जोशी सानिल गोत्र चंद्रम समर्पयामि। सरला सरस्वती कश्यप गोत्र चंद्रम समर्पयामि। दिव्यानी जोशी सानिल गोत्र चंद्रम समर्पयामि। अजय गणकरा भरद्वाज गोत्र चंद्रम समर्पयामि। अखंड प्रताप नारायण माधवान श्रावण गोत्र चंद्रम समर्पयामि। गंगाधर शास्त्री एन कश्यप गोत्र चंद्रम समर्पयामि। शक्ति प्रसाद बागची अमुक गोत्र चंद्रम समर्पयामि। सुशील शर्मा अमुक गोत्र चंद्रम समर्पयामि। वसुंधरा पैतापाला गोत्र चंद्रम समर्पयामि। मनीषा टुटेजा कश्यप गोत्र चंद्रम समर्पयामि। अशोक कुमार सिंह भरद्वाज गोत्र चंद्रम समर्पयामि। पूर्णेन्द्र शेखर दुबे कश्यप गोत्र चंद्रम समर्पयामि। रूपेश कुमार रंजन अमुक गोत्र चंद्रम समर्पयामि। सिद्धार्थ श्री एस नायर क्षत्रि गोत्र चंद्रम समर्पयामि। प्रतिभा सुरेश साल्या ऋषि गोत्र चंद्रम समर्पयामि। गेबी बासा शिवा गोत्र चंद्रम समर्पयामि। कृष्णा संस्कृति गोत्र। चंद्रम समर्पयामि। सौम्यदीप चक्रवर्ती अमुक गोत्र चंद्रम समर्पयामि। दीपक कुमार पटेल गौतम गोत्र चंद्रम समर्पयामि। बाबूलाल चौहान अमुक गोत्र चंद्रम समर्पयामि। नमिता अमुक गोत्र चंद्रम समर्पयामि। ध्रुव ज्योत चौधरी कश्यप गोत्र चंद्रम समर्पयामि। जय लक्ष्मी जनकुला गोत्र चंद्रम समर्पयामि। सचिन मानसोत्रा कश्यप गोत्र चंद्रम समर्पयामि। सौरव कुमार रामकेश गिरी सानिल गोत्र चंद्रम समर्पयामि। सतीश देवी शेट्टी गोत्र चंद्रम समर्पयामि। कुमार भानु बसु गोत्र चंद्रम समर्पयामि। जोसेफ माइकल फ्रांसिस कश्यप गोत्र चंद्रम समर्पयामि। श्रीजित वासुदेवन नायर अमुक गोत्र चंद्रम समर्पयामि। स्वास्तिक भरद्वाज गोत्र चंद्रम समर्पयामि। भास्कर अमुक गोत्र चंद्रम समर्पयामि। अशोक सेठ अमुक गोत्र चंद्रम समर्पयामि। अवंतिका भरद्वाज गोत्र चंद्रम समर्पयामि। ओमेर खान कश्यप गोत्र चंद्रम समर्पयामि। रघुरामन अमुक गोत्र चंद्रम समर्पयामि। श्रीकांत कनुमानडुल्ला गोत्र चंद्रम समर्पयामि। नम्रता राजाराम सिरोले काश्यप गोत्र चंद्रम समर्पयामि। रश्मि पुरुषोत्तम शर्मा वशिष्ठ गोत्र चंद्रम समर्पयामि। राजीव कुमार कश्यप विष्णु गोत्र चंद्रम समर्पयामि। सुसन पौल अलिमन गोत्र चंद्रम समर्पयामि। अनिर्वाण चक्रवर्ती वश गोत्र चंद्रम समर्पयामि। नीलांजन नंदी अमुक गोत्र चंद्रम समर्पयामि। तोरल बिठलानी कश्यप गोत्र चंद्रम समर्पयामि। तोरल बिठलानी कश्यप गोत्र चंद्रम समर्पयामि। उमेश चंद्र त्रिपाठी अमुक गोत्र चंद्रम समर्पयामि। अनिता अमुक गोत्र चंद्रम समर्पयामि। आकांक्षा अमुक गोत्र चंद्रम समर्पयामि। मदन मोहन बिजलापुरम अमुक गोत्र चंद्रम समर्पयामि। अमित कुमार शर्मा विशिष्ट गोत्र चंद्रम समर्पयामि। साई लक्ष्मी पटयायन कश्यप गोत्र चंद्रम समर्पयामि। रामास्वामी गणेश नरसिंहन आत गोत्र आतय गोत्र धनिष्ठा नक्षत्र मकर राशि चंद्रम समर्पयामि। कथिरवेल मुख गोत्र चंद्रम समर्पयामि। सीमाधर दुबे भरद्वाज गोत्र चंद्रम समर्पयामि। संतोष शर्मा भरद्वाज गोत्र चंद्रम समर्पयामि। अस्मिता केशव पुरी गोस्वामी अमुक गोत्र चंद्रम समर्पयामि। गिरीश जोपे अमुक गोत्र चंद्रम समर्पयामि। एकता सांडिल्य गोत्र चंद्रम समर्पयामि। वरुण गुरबचन सैनी अमुक गोत्र चंद्रम समर्पयामि। शकुंतला चौहान अमुक गोत्र चंद्रम समर्पयामि। रिया नायर कश्यप गोत्र चंद्रम समर्पयामि। लांघनोधा मयूर कुमार कड़वा पाटीदार ऋषि कश्यप गोत्र चंद्रम समर्पयामि। उमेश कुमार पराशर गोत्र चंद्रम समर्पयामि। रश्मि अंगिरस गोत्र चंदनम समर्पयामि। सुबह में दूध। आशु आकाश पराशर गोत्र नैवेद्यम समर्पयामि। श्रीदिशा अमुक गोत्र नैवेद्यम समर्पयामि। रिद्धिमान राय भरद्वाज गोत्र नैवेद्यम समर्पयामि। मनु मेनोन शिवा गोत्र नैवेद्यम समर्पयामि। अरुण संभदंडे कश्यप गोत्र नैवेद्यम समर्पयामि। निहारिका झा कश्यप गोत्र नैवेद्यम समर्पयामि। रचित बजी कश्यप गोत्र नैवेद्यम समर्पयामि। श्री हरितसा गोत्र नैवेद्यम समर्पयामि। कुमार भानु वसु गोत्र नैवेद्यम समर्पयामि। अनिर्वाण चक्रवर्ती वसु गोत्र नैवेद्यम समर्पयामि। अब बड़ा वाला एक तोरल बिठलानी कश्यप गोत्र नैवेद्यम समर्पयामि। विक्रम कलशे कश्यप गोत्र पीतवस्त्रम समर्पयामि। आशु आकाश पराशर गोत्र पीतवस्त्रम समर्पयामि। रिद्धिमान राय भरद्वाज गोत्र पीतवस्त्रं समर्पयामि। मनु मेनोन शिवा गोत्र पीतवस्त्रं समर्पयामि। अरुण सभादिंडे कश्यप गोत्र पीतवस्त्रं समर्पयामि। कुमार भानु वर्ष गोत्र पीतवस्त्रं समर्पयामि। अनिर्वाण चक्रवर्ती वर्ष गोत्र पीतवस्त्रं समर्पयामि। तोरण बिठलानी कश्यप गोत्र पीतवस्त्रं समर्पयामि। विक्रम कलसे कश्यप गोत्र पुष्पं समर्पयामि। आशु आकाश पराशर गोत्र पुष्पं समर्पयामि। अर्नामी बीज सानिल गोत्र पुष्पं समर्पयामि। शौनक सेनगुप्ता शक्त्रिगोत्र पुष्पं समर्पयामि। असीत सिंह वशिष्ठ गोत्र पुष्पं समर्पयामि। ईश्वर सिंह अमुक गोत्र पुष्पं समर्पयामि। सोनल जोशी शांडिल गोत्र पुष्पं समर्पयामि। माधव जोशी शांडिल गोत्र पुष्पं समर्पयामि। दिव्यानी जोशी शांडिल गोत्र पुष्पं समर्पयामि। कुमार भानु वत्स गोत्र पुष्पं समर्पयामि। तोरल विठलानी कश्यप गोत्र पुष्पं समर्पयामि। फ्रांसिस विक्टोरिया कश्यप गोत्र केसर समर्पयामि। विक्रम कलसे कश्यप गोत्र केसर समर्पयामि। किशोर किरण कश्यप गोत्र केसर समर्पयामि। आशु आकाश पराशर गोत्र दुई बार चढ़ाया केसर समर्पयामि। केसर समर्पयामि। श्रीदिशा अमुक गोत्र केसर समर्पयामि। पूनम नयन गोत्र केसर समर्पयामि। पवन कुमार जी are Bharadwaj गोत्र केसर समर्पयामि। भार्गव शाह अंबाजी गोत्र केसर समर्पयामि। श्रेयांश सीएम गर्ग गोत्र केसर समर्पयामि। आकाश एम अश्विनी गोत्र केसर समर्पयामि। इसमें दो बार चढ़ाई दे। सोमकंता लंका बचस गोत्र केसर समर्पयामि। केसर समर्पयामि। नाचिकेत मसूरकर वशिष्ठ गोत्र केसर समर्पयामि। अरुण संभादिंडे कश्यप गोत्र केसर समर्पयामि। निहारिका झा कश्यप गोत्र केसर समर्पयामि। अखंड प्रताप नारायण माधव श्रावण गोत्र केसर समर्पयामि। प्रणव कपूर कौशल गोत्र केसर समर्पयामि। सौनक सेनगुप्ता शक्ति गोत्र केसर समर्पयामि। सैकत राउत मधुकुल्या गोत्र केसर समर्पयामि। लैचिमी परशौर्मिन सिंडी कश्यप गोत्र केसर समर्पयामि। विश्वजीत कर्मकार अग्निश गोत्र केसर समर्पयामि। डॉक्टर आकाश सुखरामणि अमुक गोत्र केसर समर्पयामि। परामथा सुथा वाल्मीकि गोत्र केसर समर्पयामि। सोमन कुल कर्णी बसर गोत्र केसर समर्पयामि। श्रीकांत कनुमा नुल्ला गोत्र केसर समर्पयामि। धार्मिक प्रदीप भाई व्यास पौलतस्य गोत्र केसर समर्पयामि। सुखरा सिंह राजा कोड गोंड गोत्र केसर समर्पयामि। लावण्या प्याला पैंदीपाला गोत्र केसर समर्पयामि। अर्नाबी बेज सानिल गोत्र केसर समर्पयामि। असीत सिंह वशिष्ठ गोत्र केसर समर्पयामि। अमनदीप अमुक गोत्र केसर समर्पयामि। एन.आर. गोपाल कौशिक गोत्र केसर समर्पयामि। नंदना एस दास अश्लेषा गोत्र केसर समर्पयामि। विवेक कश्यप गोत्र केसर समर्पयामि। ईश्वर सिंह अमुक गोत्र केसर समर्पयामि। दीजो अमुक गोत्र केसर समर्पयामि। गौल अमुक गोत्र केसर समर्पयामि। संदीप गांगुली श्रवण गोत्र केसर समर्पयामि। कोरक कहली वश गोत्र केसर समर्पयामि। सलोनी कुमारी कश्यप गोत्र केसर समर्पयामि। अंकुर वधवा कश्यप गोत्र केसर समर्पयामि। केसर समर्पयामि। सलो धार्मिक प्रदीप भाई व्यास कौशल केसर समर्पयामि। सलोनी कुमारी कश्यप गोत्र केसर समर्पयामि। अंकुर वधवा कश्यप गोत्र केसर समर्पयामि। मोहन सुंदर एच पल्लुर गोत्र केसर समर्पयामि। मम्मस्पल सानिल गोत्र केसर समर्पयामि। मोहन सुंदरी एच पौल्लुर गोत्र केसर समर्पयामि। नीलेश चौहान वश गोत्र केसर समर्पयामि। चक्रवर्ती सौम्यदीप सानिल गोत्र केसर समर्पयामि। किरण सेवा अमुक गोत्र केसर समर्पयामि। सभ्य साची दत्ता केसर अमुक गोत्र केसर समर्पयामि। ऋषभ संजीव पांडे भरद्वाज गोत्र केसर समर्पयामि। पद्मिनी सुब्रमण्या कश्यप गोत्र केसर समर्पयामि। ऋषभ संजीव पांडे भरद्वाज गोत्र केसर समर्पयामि। डॉक्टर अरूप ज्योति बरुआ कश्यप गोत्र केसर समर्पयामि। शिव सतीश जगताप सचप गोत्र केसर समर्पयामि। सत्यवोलु साई श्रीनिवासा फणी कल्याण पराशर गोत्र केसर समर्पयामि। मुरली चंद्रशेखर पराशर गोत्र केसर समर्पयामि। खबी कुमार बरेठ कुसुम यादव बरेठ यादव गोत्र केसर समर्पयामि। सुदीप्त मुखर्जी कन्या राशि हस्ता नक्षत्र भरद्वाज गोत्र केसर समर्पयामि। सुजीत नारकर कश्यप गोत्र केसर समर्पयामि। सुशील कलास्त्री गोबरची गोत्र केसर समर्पयामि। सुशील कलास्त्री सोबरची गोत्र केसर समर्पयामि। रुचि शर्मा उपाध्याय भरद्वाज गोत्र केसर समर्पयामि। भानुप्रिया कश्यप गोत्र केसर समर्पयामि। शुभम जैन अंगस गोत्र केसर समर्पयामि। पुनीत दीक्षित भरद्वाज गोत्र केसर समर्पयामि। आनंद जय सिंह राव सिंधे कौंडिन्य गोत्र केसर समर्पयामि। श्री पोना दास कश्यप गोत्र केसर समर्पयामि। निहारिका झा कश्यप गोत्र केसर समर्पयामि। हिंदी गोत्र केसर समर्पयामि। शुभ्रा अरविंद मोहंती नागश गोत्र केसर समर्पयामि। सुदीप बारी कश्यप गोत्र केसर समर्पयामि। श्री हरिताशा गोत्र केसर समर्पयामि। श्री हरिताशा गोत्र केसर समर्पयामि। बेमपति सत्य सूर्य नारायण हरितसा गोत्र केसर समर्पयामि। वैष्णवी नागुला गोत्र केसर समर्पयामि। महिमा देसाई अमुक गोत्र केसर समर्पयामि। संतोष जैना सुभद्राशिनी जैना नागस गोत्र केसर समर्पयामि। के लता अथरेया गोत्र केसर समर्पयामि। धीरेन्द्र चंद सिंघा अमुक गोत्र केसर समर्पयामि। जयंती सोन नारायण मूर्ति कौशिक गोत्र केसर समर्पयामि। हितेश याग्निक उपमन्यु गोत्र केसर समर्पयामि। ग्रहबीला कश्यप गोत्र केसर समर्पयामि। डी कृष्ण संदीप गोदिति मोगराजुला गोत्र केसर समर्पयामि। लक्ष्मी नारायण केपी विष्णु गोत्र केसर समर्पयामि। कुमार भानु वसु गोत्र केसर समर्पयामि। कुमार भानु वसु गोत्र केसर समर्पयामि। विकास चंदेल चनेजा गोत्र केसर समर्पयामि। रवि बंसल बंसल गोत्र केसर समर्पयामि। विष्णु कुमार सुमन अमुक गोत्र केसर समर्पयामि। लक्ष्मी नारायण होता कश्यप गोत्र केसर समर्पयामि। जोसेफ माइकल फ्रांसिस कश्यप गोत्र केसर समर्पयामि। दिव्या राम कृष्णन कश्यप गोत्र केसर समर्पयामि। संतोष रविराज मजेठी अमुक गोत्र केसर समर्पयामि। ममता कुमार स्वामी अमुक गोत्र केसर समर्पयामि। लता सिंह भरद्वाज गोत्र केसर समर्पयामि। चंदन दास गुप्ता मौदगल्य गोत्र केसर समर्पयामि। बिमलेश कुमार सिंह अमुक गोत्र केसर समर्पयामि। सुशील शर्मा वशिष्ठ गोत्र केसर समर्पयामि। श्रेयस जायसवाल कश्यप गोत्र केसर समर्पयामि। प्रतिमा सतीश शिवा गोत्र केसर समर्पयामि। चिरंतन दास अलिमन गोत्र केसर समर्पयामि। डॉक्टर संदीप कुमार विश्वामित्र गोत्र केसर समर्पयामि। उत्तम कुमार पशुमुल्ला गोत्र केसर समर्पयामि। रेणु वर्षा कश्यप गोत्र केसर समर्पयामि। हर्षचल त्रिवेदी कौशिक गोत्र केसर समर्पयामि। निशांत एस शिवा गोत्र केसर समर्पयामि। अरुण चक्रवर्ती वश गोत्र केसर समर्पयामि। तोरण बिठलानी कश्यप गोत्र केसर समर्पयामि। आकांक्षा गोत्र केसर समर्पयामि। कपिल गोस्वामी निरंजन गोत्र केसर समर्पयामि। राघवेंद्र जी टीजी कौंडिन गोत्र केसर समर्पयामि। रोजनील मिश्रा भरद्वाज गोत्र केसर समर्पय। आकांक्षा वर्मा कश्यप गोत्र केसर समर्पयामि। अरविंद एमपी विष्णु गोत्र केसर समर्पयामि। अनिता ओथी योट विष्णु गोत्र केसर समर्पयामि। यालन हुंकेश कश्यप गोत्र केसर समर्पयामि। मुकेश कुमार अमुक गोत्र केसर समर्पयामि। सूरज कुमार अमुक गोत्र केसर समर्पयामि। अर्चना कौशल कौंडल्या गोत्र केसर समर्पयामि। धर्मेंद्र प्रसाद अमुक गोत्र केसर समर्पयामि। विष्णु दत्ता गौतम गोत्र केसर समर्पयामि। मंगेश अमुक गोत्र केसर समर्पयामि। दीपंकर चक्रवर्ती भरद्वाज गोत्र केसर समर्पयामि। रामास्वामी गणेश नरसिंहन आतय गोत्र धनिष्ठा नक्षत्र मकर राशि गोत्र केसर समर्पयामि। प्रीति ठाकुर सानिल गोत्र केसर समर्पयामि। अक्षय अरोड़ा कश्यप गोत्र केसर समर्पयामि। रश्मि अंग्रस गोत्र केसर समर्पयामि। आशीष कुमार कुंडू अमुक गोत्र केसर समर्पयामि। मनीष शर्मा कोणन गोत्र केसर समर्पयामि। राकेश कर केरा कश्यप गोत्र केसर समर्पयामि। नेहा जेपी विष्णु गोत्र पुनर्वसु नक्षत्र मिथुन राशि केसर समर्पयामि। निरूपा राजकुमारी अमुक गोत्र केसर समर्पयामि। कल्याण अग्रवाल अमुक गोत्र केसर समर्पयामि। आसु आकाश पराशर गोत्र लाल रक्तवस्त्रं समर्पयामि। अरुण संभा दिंडे कश्यप गोत्र रक्तवस्त्रं समर्पयामि। तोरण विठलानी कश्यप गोत्र रक्तवस्त्रं समर्पयामि। चले आसु आकाश पराशर गोत्र ऋतुफलम समर्पयामि। चलिए फिर उठाए ठो तोरल विठलानी कश्यप गोत्र ऋतुफलम समर्पयामि। ओम हरि ओम ओम यज्ञेन यज्ञमय जन्त्र देवास्तानिं धर्माणिं प्रथमानासन्नः तेहनाकं महिमानः सचत् पूर्वे साध्याः सन्ति देवा मन्त्रहीनं क्रियाहीनं भक्तिहीनं सुरेश्वरयत् पूजितं या देवी परिपूर्णतस्तु मे या देवगण सर्वे पूजा मादाय मामिकीम् इष्टकामा सिद्ध्यर्थ पुनरागमनं विहाय च। प्रार्थना पूर्वक नमस्करोमि। मंत्र पुष्पांजलि समर्पयामि। बोले गजानन भगवान की जय, बोले माता पार्वती की, बोले पवन सुत हनुमान की, बोले भगवती जगदम्बा की, बोले उमापति महादेव की, बोले सियावर रामचंद्र की, बोले कामेश्वर धाम की, बोले कामदेवती प्रिया की। नमः पार्वती पतये हर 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 महादेव शंभु। कलश ला दीजिए। मान के लिए यह पूजन आदि हुआ है, उनकी मनोकामनाओं को पूरा करें, उनका जो दाम्पत्य सुख है वह परस्पर तालमेल आदि बना रहे। यह कामदेव माता रति आदि देवी देवता से हम प्रार्थना करते हैं। नमः पार्वती पतये हर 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 महादेव शंभो। बोले कामदेव भगवान की, बोले कामेश्वर धाम की जय।